भविष्यपुराणम् उत्तरपर्व षट्षष्ट्यधिकशततमोऽध्यायः हलपङ्क्तिदानविधिवर्णनम्। श्रीकृष्ण उवाच अतः परं प्रवक्ष्यामि दानमत्यद्भुतं तव येन दत्तेन राजेन्द्र सर्वदानप्रदो भवेत्। सर्वपापप्रशमनं सर्वसौख्यप्रदायकं प्रयुक्तं हलपङ्क्त्या च सर्वदानफलप्रदम्। पङ्क्तिर्दश हला प्रोक्ता हलं स्यात्तु चतुर्गवम्। शारदारुमयान्योर्हलानि दश पण्डिताः सौवर्णपट्टसम्नद्ध रत्नवन्ते शुभानि च। योनश्च बलिनो भव्यान् व्यङ्गहीनान् स्वलङ्कृतान् वस्त्रकाञ्चन पुष्पैश्च चन्दनैर्दिग्धमस्तकान् अभग्नान् योजयेत्तेषु लाङ्गलेषु वृषांशुभान्। योक्त्राणि युगलग्नानि सवृषाणि च कारयेत् प्रतोदकीलकाबन्ध सर्वोपकरणान्विताम्। एवंविध हलैः कुर्यात् तं युक्तां हलपङ्क्तिकाम्। कर्कटं खेटकं चापि ग्रामं वा सस्यमालिनम् निवर्तनशतं वापि तदर्धं वा प्रकल्पयेत्। एवं विधां पर्वकाले दद्यात् प्रयतमानसः कार्तिक्यां छात्वैशाख्याम् उत्तरे वायने तथा जन्माक्षे ग्रहणे वापि विषुवे वा प्रदापयेत्। ब्राह्मणान् वेदसम्पन्नान् व्यङ्गहीनान् अलङ्कृतान् श्रोत्रियांश्च विनीतांश्च हलसङ्ख्यान् निमन्त्रयेत्। दशहस्तप्रमाणेन मण्डपं कारयेद्बुधः पूर्वे द्विकुडमेकं वा हस्तमात्रं सुशोभनम्। तत्र व्याहृतिभिर्होमं कुर्युस्ते द्विजसत्तमाः। पर्जन्यादित्ये रुद्रेभ्यः पायसेन यजेद्बुधः। पालाश्य समीधस्तत्र राज्यं कृष्णास्तिलास्तथा अधिवास्य च तां पङ्क्तिं धान्यमध्ये गतां शुभाम्। ततः सर्वसमीपे तु स्नातः शुक्लाम्बरशुचिः हलपङ्क्तिं योजयित्वा यजमानसमाहितः। तूर्यशङ्खनिनादैश्च ब्रह्मघोषैः सुपुष्कलैः इममुच्चारयेन्मन्त्रं गृहीतकुसुमाञ्जलिः। यस्माद्देव गणाः सर्वे हले तिष्ठन्ति सर्वदा वृषस्कन्धे सन्निहितास्तस्माद्भक्ति शिवेस्तु मे। यस्माच्च भूमिदानस्य कलां नार्हन्ति षोडशीं दानान्यन्यानि मे भक्तेर्धर्मे चास्तु दृढा सदा। एवमुक्ते ततः पङ्क्तिं प्रेरयेयोर्द्विजोत्तमाः। बीजानि सर्वरत्नानि सुवर्णं रजतं तथा। स्वयं पश्चाद्धले लग्नो विप्रहस्तेषु निर्वपेत्। यायान्निवर्तनं यावत् ततस्तु विरमेद्बुधः। प्रदक्षिणं ततः कृत्वा विप्राणां प्रतिपाद्य च सदक्षिणां विधानेन प्रणिपत्य विसर्जयेत्।
अनेन विधिना यस्तो दानमेतत् प्रयच्छति एकविंशत्कुलोपेतः स्वर्गलोके महीयते सप्तजन्मसो दारिद्र्यं दौर्भाग्यं व्याधयस्तथा न पश्यति च भूमेस्तो तथैवाधिपतिर्भवेत् दृष्ट्वा तद्दीयमानं तु दानमेतद्युधिष्ठिर आजन्मनः कृतात् पापान् मुच्यते नात्र संशयः दानमेतत् प्रदत्तं हि दिलीपेन ययातिना शिबिना निमिना चैव भरतेन च धीमता तेऽद्यापि दिवि मोदन्ते दानस्यास्य प्रभावतः तस्मात् सर्वप्रयत्नेन दानमेतन्नृपोत्तमा दातव्यं भक्तियुक्तेन स्त्रिया वा पुरुषेण वा यदि पङ्क्तिर्न विद्येत पञ्च वा चतुरोऽथवा एकमप्युक्तविधिना हलं देयं विचक्षणैः ये सन्ति लाङ्गलमुखोत्तरजो विकारा यावन्ति तद्गतधुरन्धर रोमकाणि तावन्ति शङ्करपुरे त्रियुगाणि तिष्ठेत् पङ्क्तिप्रदानमिह यत् कुरुते मनुष्यः युक्तां वृषैरतिबलैर्हलपङ्क्तिमेतां पुण्येह्नि भक्तिसहितान् द्विजपुङ्गवेभ्यः यच्छन्ति ये सुकृतिनो वसुधा समेतां ते भूभुज भुवमुपेत्य भवन्ति भव्याः ते भूभुज भुवमुपेत्य भवन्ति भव्याः इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे हलपङ्क्तिदानविधिवर्णनं नाम षट्षष्ट्युत्तरशततमोऽध्यायः।